श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दोऽसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रस्तुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न न च सम्प्रदिष्टा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रस्तुता पुराणी। निर्माणमोह जितसङ्गदोष अध्यात्मनित्या विनिवृद्धकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसञ्जरे गच्छन्तमूढाः पदमव्ययं तत् तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूता सनातनः। इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरय्यवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रैश्चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायुर्गन्धाशयानुपसेवते संस्थितं वापि भुञ्जनं वा